अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम् अनुहवं परिहवं परिवादं परिक्षवम् सर्वैर्मेरिक्तकुम्भान् वरादान् सवितस्सुवा अपपापं परिक्षवं पुण्यं भक्षीमहिक्षवम् शिवा ते पापनासिकां पुण्यगश्चाभिमे हताम्